श्रीलक्ष्मी नारायण स्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्नुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराणकथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः। गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे। शशंखचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबद्रीनाथाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहं। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहं। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहं। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहं। सर्वदेवनुतं शाश्वत सर्वतीर्थपदं विभुं
लीलयोत्पातवपुषं श्रीबद्रीशं नमाम्यहम् अनाधिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम् गन्धमादनकूटस्थं नरनारायणात्मकं वज्रेखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम् शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम् श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः शशान्तिं लभते पराम्। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भौद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुः सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्नुवन्ति दिव्यैस्तवैः वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे
नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराणकथितं श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे शशंखचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीबद्रीनाथाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहं तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहं सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहं भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहं सर्वदेवनुतं शाश्वत सर्वतीर्थपदं विभुं लीलयोत्पातवपुषं श्रीबद्रीशं नमाम्यहं अनाधिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहं गन्धमादनकूटस्थं नरनारायणात्मकं वदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहं शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहं श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः सशान्तिं लभते पराम्। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं
वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भौद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुः सायुज्यमवाप्नुयात् चान्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्नुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं
कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम् कस्तूरी तिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे शशङ्खचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीबद्रीनाथाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहं तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहं सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहं भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहं सर्वदेवनुतं शाश्वत सर्वतीर्थपदं विभुं लीलयोत्पातवपुषं श्रीबद्रीशं नमाम्यहं अनाधिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहं गन्धमादनकूटस्थं नरनारायणात्मकं वदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहं शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहं श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः सशान्तिं लभते पराम् श्रीविष्णोः शतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भौद्भवं श्रीपतिं श्रीधरं श्रीशं
मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्नुवन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे
शशंखचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबद्रीनाथाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहं तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहं सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहं भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहं सर्वदेवनुतं शाश्वत सर्वतीर्थपदं विभुं लीलयोत्पातवपुषं श्रीबद्रीशं नमाम्यहम् अनाधिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम् गन्धमादनकूटस्थं नरनारायणात्मकं वदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम् शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम् श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः सशान्तिं लभते पराम्। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भौद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां
वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्नुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे शशंखचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबद्रीनाथाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहं तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं
परमानन्ददातारं श्रीबद्रीशं नमाम्यहं। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहं। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहं। सर्वदेवनुतं शाश्वत सर्वतीर्थपदं विभुं लीलयोत्पातवपुषं श्रीबद्रीशं नमाम्यहम्। अनाधिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं वदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः सशान्तिं लभते पराम्। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं
वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्नुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे। शशङ्खचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबद्रीनाथाष्टकं भूवैकुण्ठकृतावासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहं। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहं। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहं। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहं। सर्वदेवनुतं शाश्वत सर्वतीर्थपदं विभुं लीलयोत्पातवपुषं श्रीबद्रीशं नमाम्यहम्। अनाधिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं वदरीखण्डमध्यस्थं
श्रीबद्रीशं नमाम्यहम् शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम् श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः सशान्तिं लभते पराम्। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भौद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुः सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः।